ओम श्री रुद्राय नमः। ओम श्री महाकालाय नमः। आज आप दिव्य महाकाल ककाराष्टोत्तर शतनाम स्तोत्र श्रवण करने वाले हैं, जो कि एक विशेष शक्तिशाली स्तोत्र माना जाता है। इस स्तोत्र के पाठन करने से और श्रवण करने से भगवान महाकाल की कृपा मिलती है। भगवान महाकाल की कृपा से समस्त प्रकार के कष्ट, संकट, विघ्न, विपत्ति दूर हो जाते हैं। समस्त प्रकार की नकारात्मक ऊर्जाओं का नाश होता है और दारिद्रता का भी शमन हो जाता है। ग्रह बाधाएं शांत होती हैं। महाकाल की कृपा से मन शांत होता है और कलह कलेश भी समाप्त हो जाते हैं। चलिए श्रवण करते हैं पूर्ण 5 बार महाकाल ककाराष्टोत्तर शतनाम स्तोत्र और भगवान महाकाल की कृपा प्राप्त करते हैं। स्तोत्रम कैलासशिखरे रम्ये सुखासीनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वती परिप्रच्छति। श्रीपार्वत्युवाच भक्तः श्रुतं पुरा देव भैरवस्य महात्मनः नाम्नामष्टोत्तरं शतं ककरादिमभीष्टदं गुह्यात् गुह्यतरं गुह्यं सर्वाभीष्टार्थसाधकं धनमेव दस्व देवेश यद्यहं तव वल्लभा। श्रीशिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्री स्वभावान् महादेवी पुनस्तत्त्वं त्वं प्रक्षसि। रहस्यातिरहस्यं च गोप्यात् गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात् तव शुचिस्मिते। ऊर्जयुगमं महाकाल प्रसीदेति पदद्वयं लज्जायुगमं वह्निजाय राजराजेश्वरो महान्। ॐ भूं हुं महाकाल प्रसीद प्रसीद ह्रीं ह्रीं स्वाहा। मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः। गद्यपद्यमयी वाणी गंगा निर्झरणी यथा। ओमस्य श्रीराजराजेश्वर श्रीमहाकाल ककाराद्यष्टोत्तर शतनाममाला मन्त्रस्य श्रीदक्षिणाकालिका ऋषिः विराट छन्दः श्रीमहाकालः देवता। ह्रूं बीजं ह्रीं शक्तिः स्वाहा कीलकं शरवार्थसाधने पाठे विनियोगः। शिरसि श्रीदक्षिणाकालिका ऋषये नमः। मुखे विराट छन्दसे नमः। हृदि श्रीमहाकालदेवतायै नमः। गुह्ये ह्रूं बीजाय नमः। पादयोः ह्रीं शक्तये नमः। नाभौ वाहाकीलकाय नमः। शरवाङ्गे सर्वार्थसाधने पाठे विनियोगाय नमः। ॐ ह्रां गुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रूं मध्यमाभ्यां नमः। ह्रैं अनामिकाभ्यां नमः। ह्रौं कनिष्ठिकाभ्यां नमः। ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ ह्रां हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रूं शिखायै वषट्। ह्रैं कवचाय हुं। ह्रौं नेत्रत्रयाय वौषट्। ह्रहयस्त्राय फट्। ध्यानं कोटिकालानलाभासं चतुर्भुजं त्रिलोचनं कंसानाष्टकमध्यस्थं मुण्डाष्टकविभूषितं पञ्चप्रेतिस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खरपरं चैव वामदक्षिणयो गतः। बिभ्रतं सुन्दरं देहं कंसानभस्मभूषितं नानासवैः क्रीडमानं कालिकाहृदयस्थितं दालयन्तं रतासक्तं घोरचुम्बन तत्परं श्रद्धगोमायुषंयुक्तं भैरवीगणसंयुतं जटापटलशोभाढ्यं गर्भशून्यालयस्थितं सर्वशून्यं मुण्डभूषं प्रसन्नवदनं शिवम्। ॐ गूं कूं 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 शब्दरतः कूं क्रूं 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 परायणः कविकण्ठे स्थितः कै ह्रीं ह्रूं कविपूर्णदः कपालकज्जलः समः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्ट
कापालार्घ्यपरायणः कदम्ब पुष्प सम्पूज्य कदम्ब पुष्प होमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः करमामकेलिप्रियः क्रतुः कलहं ह्रीं मन्त्रवर्णः कलह्रीं स्वरूपिणः कालभैरवो देवः कालभैरवेश्वरः कादाम्बरीपानरतः तथा कादाम्बरीकलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः परदीसवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधरः कालकण्ठः कूटस्थः कोटराश्रयः करुणः करुणावासः कौतुकी कालिकापतिः कठिनः कोमलः करणः रत्तिवासकलेवरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः विष्णुः काशीपतिः कौलः कूलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासिनः कौपीनधारी कैवरतः गतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगेहनिवासिनः कालिकारमणः कालीनायकः कालिकाप्रियः कालीशः कालिकाकान्तः कलपद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतूषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रग्रहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकाप्रियः कस्तूरी होमसन्तुष्टः कस्तूरीतर्पणोद्यतः कस्तूरीमार्जनोद्युक्तः कस्तूरीकुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यगः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेवप्रियातुरः हरपूरामोदरुचिरः हरपूरामोदधारिणः हरपूरमालाभरणः हरपूरार्णवमध्यगः प्रकशः क्रकसाराध्यः कलापपुष्परूपिणः कुशलः कुशलाकर्णी कुक्कुराशङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत कूटस्थः क्रूरदृष्टिश्च केशवाशक्तमानसः कुम्भीनस विभूषाढ्यः कुम्भीनस वधोद्यतः नाम्नामष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते ह्यचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः यः पठेत् साधकाधीशः कालीरूपो हि वर्षतः पठेद्वा पाठयेद्वापि शृणोति श्रावयेदपि वाचकं तोषयेद्वापि शभवेद् भैरवी तनुः पश्चिमाभिमुखं लिङ्गं रसशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्नां सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे आशभक्तबलिं छागं रसरान्नं च पायसं मद्यं मीनं शोणितं च दुग्धं मुद्रागुणार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरश्चरणमेतस्य सहस्राव्रतिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः रवं हस्तगतं भूयात् नात्र कार्या विचारणा मुक्तकेशोऽधिशाभासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा संसानके पृथ्वीसाकर्षणं कृत्वा नात्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचिज्जगति तले समस्ता सिद्धयो देवी वाचकश्च करे स्थिता भसमाभिमन्त्रितं कृत्वा ग्रहग्रस्ते विलेपयेत् भसमं संलेपनाद्देवी सर्वग्रहविनाशनं वन्द्यापुत्रप्रदं देवी नात्र कार्यां विचारणा गोपनीयं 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 प्रयत्नतः वायोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् श्रीभैरवागमे श्रीशिवपार्वती संवादे महाकालककाराद्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः महाकालीस्तोत्रम्
कैलासशिखरे रम्ये सुखासीनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वती परिप्रक्षति श्रीपार्वत्युवाच वक्तः श्रुतं पुरा देव भैरवस्य महात्मनः नाम्नामष्टोत्तरं शतं ककरादिमभीष्टदं गुह्यात् गुह्यतरं गुह्यं शर्वाभीष्टार्थसाधकं धनमेव दस्व देवेश यद्यहं तव वल्लभा श्रीशिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्री स्वभावान् महादेवी पुनस्तत्त्वं त्वं प्रक्षसि रहस्यातिरहस्यं च गोप्यात् गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात् तव शुचिस्मिते ऊर्जयुगमं महाकाल प्रसीदेति पदद्वयं लज्जायुगमं वह्निजाय राजराजेश्वरो महान् ॐ भूं हुं महाकाल प्रसीद प्रसीद ह्रीं ह्रीं स्वाहा मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरणी यथा ओमस्य श्रीराजराजेश्वर श्रीमहाकाल ककाराद्यष्टोत्तर शतनाममाला मन्त्रस्य श्रीदक्षिणाकालिका ऋषिः विराट छन्दः श्रीमहाकालः देवता ह्रूं बीजं ह्रीं शक्तिः स्वाहा कीलकं शर्वार्थसाधने पाठे विनियोगः शिरसि श्रीदक्षिणाकालिका ऋषये नमः मुखे विराट छन्दसे नमः हृदि श्रीमहाकालदेवतायै नमः गुह्ये ह्रूं बीजाय नमः पादयोः ह्रीं शक्तये नमः नाभौ वाहाकीलकाय नमः शर्वाङ्गे सर्वार्थसाधने पाठे विनियोगाय नमः ॐ ह्रां गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः ॐ ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखायै वषट् ह्रैं कवचाय हुं ह्रौं नेत्रत्रयाय वौषट् ह्रहयस्त्राय फट् ध्यानं कोटिकालानलाभासं चतुर्भुजं त्रिलोचनं शंसानाष्टकमध्यस्थं मुण्डाष्टकविभूषितं पञ्चप्रेतिस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खरपरं चैव वामदक्षिणयो गतः बिभ्रतं सुन्दरं देहं शंसानभस्मभूषितं नानासवैः क्रीडमानं बालिकाहृदयस्थितं लालयन्तं रतासक्तं घोरचुम्बनतत्परं रद्धगोमायुषंयुक्तं भैरवीगणसंयुतं जटापटलशोभाढ्यं गर्भशून्यालयस्थितं सर्वशून्यं मुण्डभूषं प्रसन्नवदनं शिवं ॐ ॐ कूं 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 शब्दरतः कूं क्रूं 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 परायणः कविकण्ठे स्थितः कै ह्रीं ह्रूं कविपूर्णदः कपालकज्जलः समः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्टः कपालार्घ्यपरायणः कदम्बपुष्पसम्पूज्यः कदम्बपुष्पहोमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः करमामकेलिप्रियः क्रतुः कलहं ह्रीं मन्त्रवर्णः कलह ह्रीं स्वरूपिणः कालभैरवो देवः कालभैरवेश्वरः कादाम्बरीपानरतः तथा कादाम्बरीकलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः परदीशवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधरः कालकण्ठः कूटस्थः कोटराश्रयः करुणः करुणावास
मानसः कौतुकी कालिकापतिः कठिनः कोमलः करणः रत्तिवास कलेबरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः कृष्णः काशीपतिः कौलः कूलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासिनः कौपीनधारी कैवरतः गतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगेहनिवासिनः कालिकारमणः कालीनायकः कालिकाप्रियः कालीशः कालिकाकान्तः कल्पद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतूषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रग्रहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकाप्रियः कस्तूरी होमसन्तुष्टः कस्तूरीतर्पणोद्यतः कस्तूरीमार्जनोद्युक्तः कस्तूरीकुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यगः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेवप्रियातुरः हरपूरामोदरुचिरः हरपूरामोदधारिणः हरपूरमालाभरणः हरपूरार्णवमध्यगः प्रकशः क्रकसाराध्यः कलापपुष्परूपिणः कुशलः कुशलाकर्णी कुक्कुराशङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत कूटस्थः क्रूरदृष्टिश्च केशवाशक्तमानसः कुम्भीनस विभूषाढ्यः कुम्भीनस बधोद्यतः नाम्नामष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते ह्यचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः यः पठेत् साधकाधीशः कालीरूपो हि वर्षतः पठेद्वा पाठयेद्वापि शृणोति श्रावयेदपि वाचकं तोषयेद्वापि स भवेद् भैरवीतनुः पश्चिमाभिमुखं लिङ्गं रसशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्नां सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे आशभक्तबलिं छागं रसरान्नं च पायसं मद्यं मीनं शोणितं च दुग्धं मुद्रागुणार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरच्चरणमेतस्य सहस्राव्रतिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः रवं हस्तगतं भूयात् नात्र कार्या विचारणा मुक्तकेशोऽधिशावासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा संसानके पृथ्वीसाकर्षणं कृत्वा नात्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचिज्जगतीतले समस्ता सिद्धयो देवी वाचकश्च करे स्थिता भसमाभिमन्त्रितं कृत्वा ग्रहग्रस्ते विलेपयेत् भसमं संलेपनाद्देवी सर्वग्रहविनाशनं वन्ध्यापुत्रप्रदं देवी नात्र कार्यां विचारणा गोपनीयं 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 प्रयत्नतः वायोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् श्रीभैरवागमे श्री शिवपार्वती संवादे महाकालककाराद्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः महाकालीस्तोत्रम् कैलासशिखरे रम्ये सुखासीनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वती परिप्रच्छति श्रीपार्वत्युवाच भक्तः श्रुतं पुरा देव भैरवस्य महात्मनः नाम्नामष्टोत्तरं शतं ककरादिमभीष्टदं गुह्यात् गुह्यतरं गुह्यं सर्वाभीष्टार्थसाधकं धनमेव दस्व देवेश यद्यहं तव वल्लभा श्रीशिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्री स्वभावान् महादेवी पुनस्तत्त्वं
त्वं प्रक्षसि रहस्यातिरहस्यं च गोप्यात् गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात् तव शुचिस्मिते ऊर्जयुगमं महाकाल प्रसीदेति पदद्वयं लज्जायुगमं वह्निजाय राजराजेश्वरो महान् ॐ हूं हूं महाकाल प्रसीद प्रसीद ह्रीं ह्रीं स्वाहा मंत्रग्रहण मात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरणी यथा ओमस्य श्रीराजराजेश्वर श्रीमहाकाल ककाराद्यष्टोत्तर शतनाम माला मन्त्रस्य श्रीदक्षिणाकालिका ऋषिः विराट छन्दः श्रीमहाकालः देवता ह्रूं बीजं ह्रीं शक्तिः स्वाहा कीलकं शरवार्थसाधने पाठे विनियोगः शिरसि श्रीदक्षिणाकालिका ऋषये नमः मुखे विराट छन्दसे नमः हृदि श्रीमहाकालदेवतायै नमः गुह्ये ह्रूं बीजाय नमः पादयोः ह्रीं शक्तये नमः नाभौ वाहाकीलकाय नमः शरवाङ्गे शरवार्थसाधने पाठे विनियोगाय नमः ॐ ह्रां गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः ॐ ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखायै वषट् ह्रैं कवचाय हुं ह्रौं नेत्रत्रयाय वौषट् ह्रहयस्त्राय फट् ध्यानं कोटिकालानलाभासं चतुर्भुजं त्रिलोचनं शंसानाष्टकमध्यस्थं मुण्डाष्टकविभूषितं पञ्चप्रेतिस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खरपरं चैव वामदक्षिणयो गतः बिभ्रतं सुन्दरं देहं शंसानभस्मभूषितं नानासवैः क्रीडमानं कालिकाहृदयस्थितं लालयन्तं रतासक्तं घोरचुम्बनतत्परं रद्धगोमायुषंयुक्तं भैरवीगणसंयुतं जटापटलशोभाढ्यं गर्भशून्यालयस्थितं सर्वशून्यं मुण्डभूषं प्रसन्नवदनं शिवं ॐ ॐ कूं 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 शब्दरतः कूं क्रूं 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 परायणः कविकण्ठे स्थितः कै ह्रीं ह्रूं कविपूर्णदः कपालकज्जलः समः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्टः कपालार्घ्यपरायणः कदम्बपुष्पसम्पूज्यः कदम्बपुष्पहोमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः करम कामकेलिप्रियः क्रतुः कलहं ह्रीं मन्त्रवर्णः कलह ह्रीं स्वरूपिणः कालभैरवो देवः कालभैरवेश्वरः कादाम्बरीपानरतः तथा कादाम्बरीकलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः परदीशवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधरः कालकण्ठः कूटस्थः कोटराश्रयः करुणः करुणावासः कौतुकी कालिकापतिः कठिनः कोमलः करणः रत्तिवास कलेवरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः कृष्णः काशीपतिः कौलः कूलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासिनः कौपीनधारी कैवरतः गतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगेहनिवासिनः कालिकारमणः कालीनायकः कालिकाप्रियः कालीशः कालिकाकान्तः कलपद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतोषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रग्रहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकाप्रियः कस्तूरी होमसन्तुष्टः कस्तूरीतर्पणोद्यतः कस्तूरी
मार्जलोद्युक्तः कस्तूरी कुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यगः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेवप्रियातुरः कर्पूरामोदरुचिरः कर्पूरामोदधारिणः कर्पूरमालाभरणः कर्पूरार्णवमध्यगः प्रकषः क्रकसाराध्यः कलापपुष्परूपिणः कुशलः कुशलाकर्णी कुक्कुराशङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत कूटस्थः क्रूरदृष्टिश्च केशवाशक्तमानसः कुम्भीनस विभूषाढ्यः कुम्भीनस बधोद्यतः नाम्नामष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते ह्यचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः यः पठेत् साधकाधीशः कालीरूपो हि वर्षतः पठेद्वा पाठयेद्वापि शृणोति श्रावयेदपि वाचकं तोषयेद्वापि शभवेद् भैरवीतनुः पश्चिमाभिमुखं लिङ्गं रसशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्ना सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे आशभक्तबलिं छागं रसरान्नं च पायसं मद्यं मीनं शोणितं च दुग्धं मुद्रागुणार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरश्चरणमेतस्य सहस्रावृतिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः रवं हस्तगतं भूयात् नात्र कार्या विचारणा मुक्तकेशोऽधिशावासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा संसानके पृथ्वीसाकर्षणं कृत्वा नात्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचिज्जगति तले समस्ता सिद्धयो देवी वाचकश्च करे स्थिता भसमाभिमन्त्रितं कृत्वा ग्रहग्रस्ते विलेपयेत् भसमं संलेपनाद्देवी सर्वग्रहविनाशनं वन्ध्यापुत्रप्रदं देवी नात्र कार्यां विचारणा गोपनीयं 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 प्रयत्नतः वायोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् श्रीभैरवागमे श्रीशिवपार्वती संवादे महाकालककाराद्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः महाकालिस्तोत्रं कैलासशिखरे रम्ये सुखासीनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वती परिप्रच्छति श्रीपार्वत्युवाच भक्तः श्रुतं पुरा देव भैरवस्य महात्मनः नाम्नामष्टोत्तरं शतं ककरादिमभीष्टदं गुह्यात् गुह्यतरं गुह्यं सर्वाभीष्टार्थसाधकं धनमेव दस्व देवेश यद्यहं तव वल्लभा श्रीशिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्रीस्वभावान् महादेवी पुनस्तत्त्वं त्वं प्रक्षसि रहस्यातिरहस्यं च गोप्यात् गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात् तव शुचिस्मिते ऊर्जयुगमं महाकाल प्रसीदेति पदद्वयं लज्जायुगमं वह्निजाय राजराजेश्वरो महान् ॐ भूं हुं महाकाल प्रसीद प्रसीद ह्रीं ह्रीं स्वाहा मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गङ्गा निर्झरणी यथा ओमस्य श्रीराजराजेश्वर श्रीमहाकाल ककाराद्यष्टोत्तर शतनाममाला मन्त्रस्य श्रीदक्षिणाकालिका ऋषिः विराटच्छन्दः श्रीमहाकालः देवता ह्रूं बीजं ह्रीं शक्तिः स्वाहा
कीलकम् शरवार्थसाधने पाठे विनियोगः शिरसि श्रीदक्षिणाकालिकारिषये नमः मुखे विराट छन्दसे नमः हृदि श्रीमहाकालदेवतायै नमः गुह्ये ॐ बीजाय नमः पादयोः ह्रीं शक्तये नमः नाभौ वाहाकीलकाय नमः शरवाङ्गे शरवार्थसाधने पाठे विनियोगाय नमः ॐ ह्रां गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ॐ मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः ॐ ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखायै वषट् ह्रैं कवचाय हुं ह्रौं नेत्रत्रयाय वौषट् ह्रहयस्त्राय फट् ध्यानं कोटिकालानलाभासं चतुर्भुजं त्रिलोचनं दंसानाष्टकमध्यस्थं मुण्डाष्टकविभूषितं पञ्चप्रेतिस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खरपरं चैव वामदक्षिणयो गतः बिभ्रतं सुन्दरं देहं शंसानभस्मभूषितं नानासवैः क्रीडमानं कालिकाहृदयस्थितं लालयन्तं रतासक्तं घोरचुम्बन तत्परं श्रद्धगोमायुषंयुक्तं भैरवीगणसंयुतं जटापटलशोभाढ्यं गर्भशून्यालयस्थितं सर्वशून्यं मुण्डभूषं प्रसन्नवदनं शिवं ॐ ॐ कूं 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 शब्दरतः ॐ क्रूं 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 परायणः कविकण्ठे स्थितः कै ह्रीं ह्रूं कविपूर्णदः कपालकज्जलः समः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्टः कपालार्घ्यपरायणः कदम्बपुष्पसम्पूज्यः कदम्बपुष्पहोमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः करमवामकेलिप्रियः क्रतुः कलहं ह्रीं मन्त्रवर्णः कलह ह्रीं स्वरूपिणः कालभैरवो देवः कालभैरवेश्वरः कादाम्बरीपानरतः तथा कादाम्बरीकलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः परदीशवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधरः कालकण्ठः कूटस्थः कोटराश्रयः करुणः करुणावासः कौतुकी कालिकापतिः कठिनः कोमलः करणः हृद्दिवास कलेवरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः विष्णः काशीपतिः कौलः कूलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासिनः कौपीनधारी कैवरतः गतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगेहनिवासिनः कालिकारमणः कालीनायकः कालिकाप्रियः कालीशः कालिकाकान्तः कलपद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतोषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रग्रहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकाप्रियः कस्तूरी होमसन्तुष्टः कस्तूरीतर्पणोद्यतः कस्तूरीमार्जनोद्युक्तः कस्तूरीकुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यगः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेवप्रियातुरः हरपूरामोदरुचिरः हरपूरामोदधारिणः हरपूरमालाभरणः हरपूरार्णवमध्यगः प्रकशः क्रकसाराध्यः कलापपुष्परूपिणः कुशलः कुशलाकर्णी कुक्कुराशङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत कूटस्थः क्रूरदृष्टिश्च केशवाशक्तमानसः कुम्भीनस विभूषाढ्यः कुम्भीनस वधोद्यतः नाम्नामष्टोत्तरशतम्
अष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते अचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः यः पठेत् साधकाधीशः कालीरूपो हि वर्षतः पठेद्वा पाठयेद्वापि शृणोति श्रावयेदपि वाचकं तोषयेद्वापि शभवेद् भैरवी तनुः पश्चिमाभिमुखं लिङ्गं रसशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्नां सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे आशभक्तबलिं छागं रसरान्नं च पायसं मद्यं मीनं सोडितं च दुग्धं मुद्रागुणार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरच्चरणमेतस्य सहस्राव्रतिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः रवं हस्तगतं भूयात् नात्र कार्या विचारणा मुक्तकेशोऽधिशावासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा संसानके रथवीसाकर्षणं कृत्वा नात्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचिज्जगति तले समस्ता सिद्धयो देवी वाचकश्च करे स्थिता भसमाभिमन्त्रितं कृत्वा ग्रहग्रस्ते विलेपयेत् भसमं संलेपनाद्देवी सर्वग्रहविनाशनं वन्ध्या पुत्रप्रदं देवी नात्र कार्यां विचारणा गोपनीयं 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 प्रयत्नतः वायोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् श्रीभैरवागमे श्री शिवपार्वती संवादे महाकालककाराद्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः महाकालीस्तोत्रम् कैलासशिखरे रम्ये सुखासीनं जगद्गुरुं प्रणम्य परया भक्त्या पार्वती परिप्रच्छति श्रीपार्वत्युवाच वक्तः श्रुतं पुरा देव भैरवस्य महात्मनः नाम्नामष्टोत्तरं शतं ककरादिमभीष्टदं गुह्यात् गुह्यतरं गुह्यं सर्वाभीष्टार्थसाधकं धनमेव दस्व देवेश यद्यहं तव वल्लभा श्रीशिवोवाच लक्षवारसहस्राणि वारितासि पुनः पुनः स्त्री स्वभावान् महादेवी पुनस्तत्त्वं त्वं प्रक्षसि रहस्यातिरहस्यं च गोप्यात् गोप्यं महत्तरं तत्ते वक्ष्यामि देवेशि स्नेहात् तव शुचिस्मिते ऊर्जयुगमं महाकाल प्रसीदेति पदद्वयं लज्जायुगमं वह्निजाय राजराजेश्वरो महान् ॐ भूं हुं महाकाल प्रसीद प्रसीद ह्रीं ह्रीं स्वाहा मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गङ्गा निर्झरणी यथा ओमस्य श्रीराजराजेश्वर श्रीमहाकाल ककाराद्यष्टोत्तर शतनाममाला मन्त्रस्य श्रीदक्षिणाकालिकारिषिः विराटच्छन्दः श्रीमहाकालः देवता ह्रूं बीजं ह्रीं शक्तिः स्वाहा कीलकं शरवार्थसाधने पाठे विनियोगः शिरसि श्रीदक्षिणाकालिकारिषये नमः मुखे विराटछन्दसे नमः हृदि श्रीमहाकालदेवतायै नमः गुह्ये ह्रूं बीजाय नमः पादयोः ह्रीं शक्तये नमः नाभौ वाहाकीलकाय नमः शरवाङ्गे सर्वार्थसाधने पाठे विनियोगाय नमः ॐ ह्रां गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ॐ मद्धवाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठा
पादाभ्यां नमः। ॐ ह्रां हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रूं शिखायै वषट्। ह्रैं कवचाय हुं। ह्रौं नेत्रत्रयाय वौषट्। ह्रहयस्त्राय फट्। ध्यानं कोटिकालानलाभासं चतुर्भुजं त्रिलोचनं दंसानाष्टकमध्यस्थं मुण्डाष्टकविभूषितं पञ्चप्रेतिस्थितं देवं त्रिशूलं डमरुं तथा खड्गं च खरपरं चैव वामदक्षिणयो गतः बिभ्रतं सुन्दरं देहं शंसानभस्मभूषितं नानासवैः क्रीडमानं कालिकाहृदयस्थितं लालयन्तं रतासक्तं घोरचुम्बन तत्परं रद्धगोमायुषंयुक्तं भैरवीगणसंयुतं जटापटलशोभाढ्यं गर्भशून्यालयस्थितं सर्वशून्यं मुण्डभूषं प्रसन्नवदनं शिवम्। ॐ ॐ कूं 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 शब्दरतः कूं क्रूं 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 परायणः कविकण्ठस्थितः कै ह्रीं ह्रूं कविपूर्णदः कपालकज्जलः समः कज्जलप्रियतोषणः कपालमालाभरणः कपालकरभूषणः कपालपात्रसन्तुष्टः कपालार्घ्यपरायणः कदम्बपुष्पसम्पूज्यः कदम्बपुष्पहोमदः कुलप्रियः कुलधरः कुलाधारः कुलेश्वरः कौलव्रतधरः करमामकेलिप्रियः क्रतुः कलहं ह्रीं मन्त्रवर्णः कलह्रीं स्वरूपिणः कालभैरवो देवः कालभैरवेश्वरः कादाम्बरीपानरतः तथा कादाम्बरीकलः करालभैरवानन्दः करालभैरवेश्वरः करालः कलनाधारः परदीशवरप्रदः करवीरप्रियप्राणः करवीरप्रपूजनः कलाधरः कालकण्ठः कूटस्थः कोटराश्रयः करुणः करुणावासः कौतुकी कालिकापतिः कठिनः कोमलः करणः रत्तिवास कलेवरः कलानिधिः कीर्तिनाथः कामेन हृदयङ्गमः कृष्णः काशीपतिः कौलः कूलचूडामणिः कुलः कालाञ्जनसमाकारः कालाञ्जननिवासिनः कौपीनधारी कैवरतः गतवीर्यः कपिध्वजः कामरूपः कामगतिः कामयोगपरायणः कामसम्मर्दनरतः कामगेहनिवासिनः कालिकारमणः कालीनायकः कालिकाप्रियः कालीशः कालिकाकान्तः कलपद्रुमलतामतः कुलटालापमध्यस्थः कुलटासङ्गतोषितः कुलटाचुम्बनोद्युक्तः कुलटाकुचमर्दनः केरलाचारनिपुणः केरलेन्द्रग्रहस्थितः कस्तूरीतिलकानन्दः कस्तूरीतिलकाप्रियः कस्तूरी होमसन्तुष्टः कस्तूरीतर्पणोद्यतः कस्तूरीमार्जनोद्युक्तः कस्तूरीकुण्डमज्जनः कामिनी पुष्पनिलयः कामिनी पुष्पभूषणः कामिनी कुण्डसंलग्नः कामिनी कुण्डमध्यगः कामिनी मानसाराध्यः कामिनी मानतोषितः काममञ्जीररणितः कामदेवप्रियातुरः हरपूरामोदरुचिरः हरपूरामोदधारिणः हरपूरमालाभरणः हरपूरार्णवमध्यगः प्रकषः क्रकसाराध्यः कलापपुष्परूपिणः कुशलः कुशलाकर्णी कुक्कुराशङ्गतोषितः कुक्कुरालयमध्यस्थः काश्मीरकरवीरभृत कूटस्थः क्रूरदृष्टिश्च केशवाशक्तमानसः कुम्भीनसविभूषाढ्यः कुम्भीनसवधोद्यतः नाम्नामष्टोत्तरशतं स्तुत्वा महाकालदेवं ककारादिजगद्वन्द्यं गोपनीयं प्रयत्नतः य इदं पठते प्रातः त्रिसन्ध्यं वा पठेन्नरः वाञ्छितं समवाप्नोति नात्र कार्या विचारणा लभते ह्यचलां लक्ष्मीं देवानामपि दुर्लभां पूजाकाले जपान्ते च पठनीयं विशेषतः यः पठेत् साधकाधीशः कालीरूपो हि वर्षतः पठेद्वा पाठयेद्वापि शृणोति श्रावयेदपि वाचकं तोषयेद्वापि स भवेद् भैरवी तनुः पश्चिमाभिमुखं लिङ्गं रसशून्यं शिवालयं तत्र स्थित्वा पठेन्नाम्नां सर्वकामाप्तये शिवे भौमवारे निशीथे च अष्टम्यां वा निशामुखे माशभक्तबलिं छागं रसरान्नं च पायसं मद्यं मीनं शोणितं च दुग्धं
मुद्रागुणार्द्रकं बलिं दत्त्वा पठेत् तत्र कुबेरादधिको भवेत् पुरश्चरणमेतस्य सहस्राव्रतिरुच्यते महाकालसमो भूत्वा यः पठेन्निशि निर्भयः रवं हस्तगतं भूयात् नात्र कार्या विचारणा मुक्तकेशोऽधिशाभासः ताम्बूलपूरिताननः कुजवारे मध्यरात्रौ होमं कृत्वा संसानके पृथ्वीसाकर्षणं कृत्वा नात्र कार्या विचारणा ब्रह्माण्डगोले देवेशि या काचिज्जगति तले समस्ता सिद्धयो देवी वाचकश्च करे स्थिता भसमाभिमन्त्रितं कृत्वा ग्रहग्रस्ते विलेपयेत् भसमं संलेपनाद्देवी सर्वग्रहविनाशनं वन्ध्या पुत्रप्रदं देवी नात्र कार्यां विचारणा गोपनीयं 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 प्रयत्नतः वायोनिरिव गोप्तव्यं न देयं यस्य कस्यचित् श्रीभैरवागमे श्रीशिवपार्वती संवादे महाकालककाराद्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः ॐ महाकालाय नमः।